वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरौ। रघुवंशस्य प्रथमसर्गे अस्माभिः कालिदासेन यथा रघुवंशस्य अथवा रघुवंशीय राज्ञां वर्णनं कृतं तद् अस्माभिः किञ्चित् किञ्चित् पठितं। ततः अनन्तरं कालिदासः साक्षात् प्रथमः राजा यः भवति दिलीपः तस्य वर्णनम् अधुना करोति। कथम् आसीत् राजा दिलीपः तस्य विषयकम् अस्माभिः दृष्टं। सः आत्मानं रक्षितुं कदापि साम दाम दण्ड भेद इत्यादीनां प्रयोगं न कृतवान्। सः सर्वत्रापि अत्रस्तस्सन् अभीतस्सन् आत्मानं जुगोप, स्वस्वात्मरक्षणं कृतवान्। तस्यापि भयं तस्य राज्ये नासीत्। सः धर्मं भेजे नाम सः धर्मं सेवितवान्। पुनः सः अनासक्तस्सन् अथवा असक्तस्सन् सुखम् अन्वभूत्। तस्मिन् राजनि नाम दिलीपे विरुद्धगुणाः एकत्र निवसन्ति स्म। ज्ञानमपि आसीत्, ज्ञानेन सह मौनमपि आसीत्। शक्तिः अपि आसीत्, शक्त्या सह क्षमा अपि, क्षमा नाम्नः गुणः अपि आसीत्। सः दानम् इत्यादिकमपि करोति स्म। दानेन सह प्रशंसा, सह स्वस्य प्रशंसा कदापि न करोति स्म। एते सर्वेपि विरुद्धाः गुणाः बान्धवाः इव तस्य राजनि दिलीपे एकत्र निवसन्ति स्म। अयं राजा ज्ञानेन वृद्धः सञ्जातः इति अपि एकं तत्र उपमा अस्माभिः दृष्टा। अपरा उपमा कालिदासेन प्रदीयते। अयं राजा प्रजायाः पिता अभूत्। पिता भवितुं किं किम् आवश्यकं भवति? तस्य यदि ज्ञानम् आवश्यकं चेत् अयं श्लोकः 24th श्लोकः द्रष्टव्यः। सः किं किम् अकुर्वन्, क्षम्यतां, सः किं किम् अकरोत् उच्यते विनय आधानं सः अकरोत्। नाम किं? यत् संस्कार विशिष्टः भवति सः दातव्यः भवति प्रजानां कृते। सो ये संस्काराः आवश्यकाः, यद्यद् ज्ञानम् आवश्यकं तत्सर्वं सः दत्तवान्। इतोपि किं कृतवान्? रक्षणं कृतवान्। यदा यदा आवश्यकता भवति स्म तदा तदा प्रजानां रक्षणं सः कृतवान्। न केवलं रक्षणं, न केवलं ज्ञानाधानं, किन्तु भरणात् तेषां पोषणमपि सः करोति स्म। तेषां कृते ज्ञानदानं, विवेकदानम् अथवा विनय आधानं, तेषां रक्षणं तथा तेषां जनानां भरणमपि अयं दिलीपः करोति स्म। इति कृत्वा राजा दिलीपः प्रजानां पिता अभूत्। Then what about their fathers? Their fathers only janma hetavah. They became only janma hetav. They just gave birth, but all other needs were taken care of by Dileep Raja. Then whenever it is needed, he used to punish those who were punishable. He used to punish them. For what? Sthiti, praja sthiti athva praja pratishtha, if you want to keep safely, then those who are punishable, they should be punished. He got married for what purpose? Prasuta. He wanted praja. He wanted putra santana prapti athva santana prapti. That's how he got married. And his artha and kama are not artha kama for their purposes, but ultimately artha also and kama also became dharma. Why? Because he used to earn money
for prajasthiti, and he used to enjoy kama for prasuti. Prasuti in the sense for santana prapti. That's how both were connected to dharma. Essentially, they both artha and kama became dharma only. And he did his action or whatever yajna etc. he used to do for Indra. So Gam Yajnaya Dudoha Nama, he used to perform yajna etc. For that purposes, he used to collect taxes. He just drained that earth. That's how that shloka goes. And when he used to perform yajna, Indra, the Lord Indra, used to get happy, and that's how he used to do Parjanya, Vrishtipat he used to do on earth. For what purpose? Sasyaya. वदन्तु किमपि प्रष्टव्यमस्ति वा नास्ति खलु सस्याय मघवादिवम् इत्यादिकम् अस्माभिः एतावता दृष्टं पुनः अयं श्लोकः एकवारं द्रष्टव्यः दर्शयामि पश्यन्तु दुदोह गाम सह यज्ञाय सह इत्यत्र विसर्गस्य लोपः अभूत् कस्मात् अभूत् भवन्तः जानन्ति एव अस्माभिः नियमः दृष्टः विसर्गसन्धि सन्धेः उपान्त्यसूत्रं भवन्तः पश्यन्तु अस्तु सह दिलीपः यज्ञाय गाम दुदोह अर्थः दृष्टः आसीत् यज्ञाय यज्ञस्य कृते गाम नाम अत्र पृथ्वीम् इति स्वीकुर्मः पृथ्वीं दुदोह he drained the earth for performance of yajna sacrifice. Then what yajna did for him? If he used to perform yajna for Indra, then what yajna used to do for him? So Kalidasah says मघवा नाम इंद्रः दिवं सस्याय दुदोह दिवं नाम स्वर्गम दुदोह he drained. Now he used to drain divam means swargam. Who? Indra. For what purposes? For the growing purposes of crops. Sasyaya, crops, for growing of sasya etc. Okay. Then sampad vinimayena ubhavapi bhuvanadvayam dadatuhu means what? Dadatu means they used to sustain both bhuvanadvayam, prithvi loka and swarga loka. Who used to sustain swarga loka? Ayam Raja Dilipah by performing yajna, and prithvi loka was sustained by Indra by giving rain. That's how both sustain prithvi loka also and Swargaloka also by Vinimayena. That's how Gita Yaha third chapter's theme, if you see, third or fourth, I guess, third one. There Parasparam Devan Bhavayatan Kim Kah Shloka Sah Devan Bhavayatanena Te Deva Bhavayantu Vah Parasparam Bhavayantah Shreyah Paramavapsyatha. That's how that shloka goes. You can refer that. Parasparam bhavayant. Okay, now this is interested again. How he used to run a kingdom, that's how this shloka says. In his kingdom there was no taskarata, चोरी ही नहीं होती थी. तो उसके बारे में अभी बोलते हैं. नकिलानुययुस्तस्य राजानो रक्षितुर्यशः व्यावृता यत्परस्वेभ्यः श्रुतौ तस्करता स्थिता. राजानः अन्ये राजानः अन्ये नृपाः इति अर्थः. रक्षितुः रक्षिता कः? प्रजायाः रक्षितः कः आसीत्? दिलीपः. तस्य रक्षितुः दिलीपस्य यशः न अनुययुः. अनु इति उपसर्गः. याति धातु वर्तते
ययुः इति तस्य लिट् लकारान्तरूपं न ययुः नाम किं न अनुययुः they did not attain who other kings did not attain what fame of whom तस्य दिलीपस्य फेम दिलीपस्य कीर्तिः अथवा दिलीपस्य यशः न अनुययुः they didn't get the fame which was attained or which was प्राप्त by दिलीप राजा why यद तस्करता परस्वेभ्य व्यावृत्ता परस्व स्व इत्यस्य अर्थं भवति धनम स्व इति शब्दस्य धनम इति अपि एकः अर्थः परनाम अन्येषां धनम तद् उच्यते परस्व परस्वेभ्य परधनेभ्य तस्करता व्यापृता परस्वेभ्य तस्करता व्यापृता. That is the meaning. Let's see what Kale says about this. For theft, having turned away from men's property, others' property. And what happened? Sa taskarata shrutau eva sthita babhuva. That word only heard or that word were available only for hearing. तस्कर्ता नाम्नः शब्दः केवलं श्रवणार्थम् एव लभ्यते स्म. वस्तुतः व्यावहारिक चौर्य कार्यं तथा तत्र कुत्रापि न भवति स्म इति अभिप्रायः. तत्र आङ्ग्लभाषायाम् अस्य सम्पूर्णस्य श्लोकः यथावत् वक्तुं किञ्चित् इतोपि अभ्यासः आवश्यकः. अस्तु. सो व्हाट इज द मीनिंग ऑफ दिस श्लोक इन शॉर्ट? अन्ये राजानः अन्ये ये नृपाः आसन् ते नृपाः यद् दिलीपेन प्राप्तं यशः आसीत् तद् यशं ते न प्राप्नुयुः. कस्मात्? अयम् एतावत् महान् राजा आसीत् तस्य राज्ये तस्करता नाम चोरकार्यम् एव न भवति स्म. अस्तु, चोरकार्यं न भवति स्म चेत् किं भवति स्म? चोरकार्यं किमर्थं न? चोरकार्यम् इत्यस्य पुनः अर्थद्वयम् अहम् अत्र वदामि, पश्यन्तु. तस्करता अयं शब्दः अस्ति खलु, अस्य परस्वेभ्यः इत्यस्य अर्थम् एवं प्रतिपादयामि. Avinash, stop sharing. जी, no, I am not sharing now. I will share it. What I wanted to say, परस्व, जो दूसरों का धन होता है ना, उनसे हटी हुई मतलब व्यापृता, हटी हुई जो नजर है अथवा दूसरों के धन से हटी हुई तस्करता जो है वो केवल शब्द मात्र में ही रह गई थी. मतलब क्या भाव यह है कि दिलीप के राज्य में जो दिलीप का जो राज्य था उसमें कभी भी चोरी नहीं होती थी. इसलिए मानो तस्करता शब्द जो है उसकी ही चोरी हो गई. तस्करता इस शब्द की चोरी हो गई. चोर कार्य ऐसा जो शब्द होता है ना, उस चोर कार्य रूपी शब्द की ही चोरी हो गई, ऐसा एक अर्थ ले सकते हैं. और दूसरा अर्थ करेंगे कि इसके राज्य में इतना निपुण राजा था कि इसके राज्य में कभी भी चोरी नहीं होती थी. और चोर कार्य अथवा तस्करता यह जो शब्द है ना, ये केवल सुनने के लिए ही अवशिष्ट था. ऐसे दो अर्थ हम कर सकते हैं. पहला अर्थ ऐसा करेंगे कि चोरी ये जो शब्द है ना, यही इसकी चोरी कर ली लोगों ने, मतलब बचाई नहीं, चोर कार्य बचाई नहीं. और दूसरा अर्थ करेंगे कि तस्करता ये जो शब्द है ना, ये केवल सुनने मात्र ही रह गया, इतना निपुण राजा था. तो यहाँ मल्लिनाथ जी क्या बोलते हैं उसके बारे में थोड़ा देखते हैं. राजानः अन्ये नृपाः रक्षितुः नाम भयेभ्यः त्राता इत्यस्य प्रोटेक्टर इति अर्थः. भयस्य त्राता कः? दिलीपः. तस्य षष्ठी विभक्ति कृता. रक्षितुः भयस्य त्रातुः तस्य राज्ञः दिलीपस्य. यशः न अनुययुः किल खलु इत्यस्य. इंडीड nobody attained that fame of Dileep. That is the meaning of first line. Now next. Yat कस्मात् कारणात् they didn't? यस्मात् कारणात् तस्करता चौर्यम
परस्वेभ्यः, परस्व इत्यस्य कः अर्थः? परधनेभ्यः स्वविषयभूतेभ्यः व्यावृता सती श्रुतौ एव, श्रुतौ नाम वाचक शब्दे इति अर्थः क्रियते, स्थिता प्रवृत्ता। अयं शब्दः तस्कर्ता अन्येभ्यः धनेभ्यः व्यापृता अथवा व्यावृता, इट वाज व्हाट अनदर वर्ड, निवृत्त, and that word was available for only hearing. अत्र उच्यते अपहार्यान्तराभावात् तस्कर शब्दः एव अपहृतः इति मल्लिनाथेन अर्थः क्रियते. मीन्स व्हाट? that taskarta word was अपहृत, it was taken away by all peoples, means चोरी नहीं होती थी. अथवा अत्यंत असति अपि अर्थे हि अर्थे ज्ञानम शब्दः करोति हि इति न्यायेन शब्दे स्थिता स्फुरिता न तो स्वरूपतः. व्यावहारिक चोरी ही नहीं होती थी तो शब्दे स्थिता स्फुरिता, तस्करता जो शब्द है ना, ये केवल सुनने मात्र ही था. ऐसे दो अर्थ मल्लिनाथ जी ने किए हैं. ठीक है, आगे जाते. हाँ, एतदपि एकम द्वेषोऽपि सम्मतः शिष्टः तस्यार्थस्य यथौषधम् त्याज्यो दुष्टः प्रियोऽप्यासीत् अंगुलीवोरगक्षता उरगक्ष हाँ अंगुलीवोरगक्षता इति. तस्य अन्वयं प्रदर्शयामि. अत्र कृतः स्यात् मया. हाँ, शिष्टः यः व्यक्तिः भवति स्म, शिष्टः साधुः. यदि कश्चन शिष्टः अस्ति, यदि सः द्वेष्यः सन् अपि, यदि कश्चन साधु व्यक्ति वर्तते, सः मम शत्रुः अस्ति चेत् मया यत् सन्मानः प्रदातव्यः तस्मै, सः सन्मानः प्रदातव्यः एव. कस्मात्? यद्यपि सः द्वेष्यः स्यात्, किन्तु सः शिष्टः अस्ति. दिलीपस्य कृते अपि शिष्टः व्यक्ति द्वेष्यः सन् अपि शिष्ट एव भवति स्म. मीन्स व्हाट? अ गुड मैन, दो अनफ्रेंडली, he used to accept him as friend only, even though he used to shatru, but because he was shishta, so he used to accept him. That is one. Second one, what is the example for this? Like औषधम, टेस्ट को क्या बोलते हैं? स्वादेन औषधम तिक्तं भवति, बिटर भवति. तथापि वयं स्वीकुर्मः खलु. तादृशं यद्यपि शिष्टः द्वेष्यः अपि सः शिष्टत्वात् आदरणीयः भवति, सन्माननीयः भवति इति अर्थः. यदि कश्चनः प्रियः व्यक्ति भवति. I think the word you are trying to use is bitter medicine. Bitter medicine. So आर्तस्य औषधं यथा तस्य सम्मतः आसीत्. अत्र कथम् आर्तः स्वीकर्तव्यः? यदि कश्चन द्वेष्यः व्यक्ति भवति, शत्रु व्यक्ति भवति, सः शिष्टः अस्ति इति कृत्वा सः दिलीपस्य सम्मतः, तस्य सम्मतः आसीत्. He was, सम्मत means acceptable to him. Like just as medicine is to the sick. डिस्टेस्टफुल. ओके, डिस्टेस्टफुल नया शब्द है मेरे लिए. ठीक है. दुष्टः, यदि कश्चन प्रियः व्यक्ति भवति, वी लाइक समवन, बट इफ ही इज अ दुष्ट, वी हैव टू लेट गो हिम. दैट इज द रूल. इज फॉर दैट ही गिव्स द एग्जांपल ऑफ उरगक्षता अंगुली. इफ अंगुली इज देयर एंड इट इज बिटन बाय कोबरा or snake, then we have to cut it off, that anguli. Even though we love that, but we have to cut it off. Why? It is going to make us sick. That's how. That is the shloka. Priyah
कश्चन यदि भवति सः प्रियः दुष्टः अस्ति इति कृत्वा तस्य त्यागः कर्तव्यः वा? यदि सः व्यक्तिः प्रियः सः त्यक्तव्यः, कस्मात्? सः दुष्टः वर्तते इति कृत्वा तस्य त्यागः एव। दुष्टः प्रियः सन् अपि तस्य असम्मतः इति कृत्वा वयं स्वीकर्तुं शक्नुमः। कीदृशम्? उरगक्षता अङ्गुली इव त्याज्यः आसीत्। अधुना अत्र पश्यन्तु, इदं पदम् अत्र आनेतव्यं। दुष्टः प्रियः सन् अपि, दुष्ट प्रिय होता हुआ भी त्याज्यः आसीत्। कीदृशः त्याज्यः आसीत्? यथा उरग, उरेण गच्छति इति उरगः नाम सर्पः, तेन क्षता नाम दंशिता अंगुली यदि भवति, सा अंगुली यथा त्याज्या भवति तादृशम् एव दुष्टजनं त्यक्तव्यम् इति अर्थः। यद्यपि सः प्रियः किन्तु त्यक्तव्यः। तस्य कृते शास्त्रप्रमाणमपि प्रतिपादयति मल्लिनाथः। पश्यामः। शिष्टः जनः द्वेष्यः शत्रुः अपि सन् सम्मतः नाम अनुमतः आसीत्। अनुमतः आसीत् अत्र आनेतव्यमः। अस्तु, कीदृशं? यथा आर्तस्य, आर्त नाम रोगिणः, औषधं यथा आर्तस्य औषधं भवति, आर्तस्य कृते रोगिणः कृते औषधं सम्मतं भवति, तादृशमेव दिलीपस्य कृते शिष्टः जनः अनुमतः आसीत्। द्वेष्यः सन् अपि शिष्टः अनुमतः आसीत्। अग्रिमं वाक्यं, दुष्टः जनः प्रियः अपि, प्रेमास्पदीभूतः अपि, प्रेमपात्रमपि यदि सः अस्ति, तथापि उरगक्षता, उरगक्षता सर्पदष्ट अंगुली इव त्याज्यः आसीत् इति अर्थः। कः न्यायः अत्र उपयुज्यते? उच्यते तत्र शास्त्रेषु स्मृतिग्रन्थेषु एवम् उच्यते, छिन्द्यात् नाम वी शुड कट इट ऑफ। व्हाट? बाहुमपि दुष्टम् आत्मनः, आत्मनः स्वात्मनः दुष्टं बाहुः, क्षम्यतां, दुष्टं बाहुं छिन्द्यात्। यदि बाहुः नाम हस्तः दुष्टः वर्तते, नाम दुष्टः कथम् अत्र अर्थं कर्तुं शक्यते? दुष्ट नाम यस्मिन् हस्ते यदि विकारः अस्ति, किमपि रोगता तत्र वर्तते, आर्तता तत्र वर्तते चेत् सः हस्तः अपि कट् करणीयः भवति। यदि न क्रियते चेत् सम्पूर्णं शरीरं तादृशं भवति। तत्र तादृशः कोऽपि रोगः स्यात् खलु। जो हाथ से शुरुआत होता है, नहीं तो पैर से शुरुआत होता है, पैर कट करना पड़ता है, नहीं किया तो संपूर्ण शरीर में वो रोग फैल जाता है। वही प्रमाण यहाँ दे रहे आत्मनः। जब भी हमें हमारा हाथ पैर जो भी है प्रिय है, लेकिन आत्मनः दुष्टम बाहुम छिन्द्यात्, यदि हाथ कट करना पड़े ना कर दे, ऐसा न्याय है। और उस न्याय से यदि कोई व्यक्ति प्रिय है लेकिन यदि वो दुष्ट है ना, उसका त्याग करना चाहिए, ये सिद्धांत है। वही सिद्धांत यहाँ बोल रहे हैं, तस्य शिष्टः एव बंधुः दुष्टः एव शत्रुः। जो शिष्ट व्यक्ति थे वो उनके बंधु थे दिलीप के, और जो दुष्ट व्यक्ति था वो उनका शत्रु था। अभी देखो, ऐसे दिलीप राजा थे। यद्यपि द्वेष्यः किंतु यदि सः शिष्टः सः तस्य बंधुः, यद्यपि प्रियः किंतु दुष्टः सः तस्य शत्रुः। तादृशः आसीत् राजा दिलीपः। अधुना अस्मिन् श्लोके दिलीपस्य राज्ञः अथवा राज्ञः दिलीपस्य परोपकारित्वम् अत्र वदन्ति। तं वेधा विददे नूनं महाभूतसमाधिना, तथा हि सर्वे तस्यासन् परार्थैकफला गुणाः। तस्य गुणाः परार्थैकफलाः आसन्। ये गुणाः दिलीपराजनी आसन् ते सर्वेपि तस्य गुणाः परम अर्थम अथवा परस्मै अर्थ एकफला इत्यादिकं कर्तुं शक्यं। कथं क्रियते पश्यामः। तस्य समासविग्रहः इत्यादिकं मल्लिनाथ प्रददाति एव। अन्वयं प्रति गच्छामः। नूनं निश्चयेन, इंडीड,
what vedha vedha srashta srashta नाम विधाता विधाता नाम ब्रह्मदेवः किम अकरोत् सः ब्रह्मदेवः विदधे विदधे नाम he gave what महाभूत समाधिना महाभूत भवन्तः जानन्ति पंचमहाभूतानि सन्ति महाभूत समाधिना the ingredients of all five elements he put into Dilip. What is the special about this? All beings have pancha mahabhuta nirmita shariram. No, but yatha bhutanam pancha mahabhutanam paropkararth gunaha bhavanti तादृशाः गुणाः अस्य दिलीपस्य अपि आसन् तदुच्यते तथा हि तस्य सर्वे गुणाः परार्थैकफलाः आसन् यदि पंचमहाभूतं पश्यामः पंचमहाभूतानां गुणानां यदि दर्शनं कर्तुम् अर्हन्ति चेत् एकैकं वदामि पृथ्वी अस्याः कतिपयाः गुणाः भवन्ति बहवः गुणाः भवन्ति खलु यथा एकं क्षमा इति क्षमा नाम्नः गुणः पृथिव्याः इति एकम् अथवा परार्थाय सा सर्वं धनधान्यादिकम् उत्पादयति तदेकं जलं किमर्थं वर्तते प्राणिनां पिपासां शमयितुं जलं कार्यरतं भवति पृथ्वी आप तेजः अग्निः भवन्तः एतत् सर्वं जानन्ति न तत्र प्रतिपादनीयम् अस्तु मल्लिनाथः किं वदति वेदा नूतनः शब्दः अस्माकं कृते वेदाः नाम किं स्रष्टा अस्य कथम् आनीतः अयं शब्दः उच्यते अमरकोशः अस्ति खलु तस्मात् मया स्वीकृतः स्रष्टा नाम किं प्रजापतिः नाम किं वेदाः स्रष्टा प्रजापतिर्वेदाः इति अमरः इति कृत्वा पुनः वोकेबुलरी बिल्ड कर्तव्या वेदा स्रष्टा इतोपि एकः शब्दः प्रतिपाद्यते प्रजापतिः किं वेदा किं विददे किं ससर्ज किम् उत्पादितवान् उच्यते तं दिलीपं तम इत्यस्य दिलीपं समाधिः महाभूत समाधिना विददे समाधिः नाम किम् उच्यते समाधीयते एकत्रीक्रियते अनेन इति कारण सामग्री समाधि इत्यस्य कारण सामग्री इति अर्थः क्रियते हाँ महाभूतानां यह समाधिः महाभूतानां या कारण सामग्री तेन समाधिना समाधि इति पुल्लिङ्गः शब्दः तेन समाधिना सह विदधे तं दिलीपं विदधे ही मेड और ही उत्पादितवान् उत्पन्नम् अकरोत् कं दिलीपम तो प्रजापति दिलीपम ससर्ज दिलीपम उत्पादितवान् इति अर्थः ब्रह्मदेव इटसेल्फ हिमसेल्फ क्रिएटेड दिलीप राजा है ना किसी स्पेशल व्यक्ति के लिए हम ऐसा बोलते हैं कि अरे इनको तो स्वयं ब्रह्मा जी ने बनाया है ऐसे बोलते हैं वैसे ही दिलीप राजा को ब्रह्मा जी ने स्वयं अपने हाथों से बनाया समय दे करके बनाया ऐसे नहीं कि बाकी लोगों की तरह नहीं ऐसा ठीक है क्योंकि इस दिलीप में जो महाभूतों में गुण होते हैं ना परोपकाराय वैसे ही सारे गुण इनमें भी थे नूनम ध्रुवम इति उत्प्रेक्षालंकारः अत्र किं प्रतिपाद्यते अस्तु 10 निमेषाः अवशिष्टा तथा हि कस्मात् कारणात् उच्यते तस्य राज्ञः सर्वे गुणाः यथा रूपरसादि महाभूत गुणवत् रूपरस इत्यादिकं सर्वं महाभूतानां गुणाः इति वर्तन्ते तद्गुणवत् एव परार्थः नाम किं परप्रयोजनम् अन्येषां कृते उपयोगिनम् इति अर्थः एव एकं मुख्यं फलम् येषां ते तथोक्ताः परार्थैकफला नाम किं परं प्रयोजनम् अन्येषां कृते येषां प्रयोजनं वर्तते अन्येषां साधु यथा भवेत् कल्याणं यथा भवेत् तादृशं तदेव फलं येषां गुणानां
अन्येषां कल्याणम् एव फलं तेषां गुणानां वर्तते, तादृशाः गुणाः दिलीपस्य आसन्। अभी उसके लिए आगे बोलते हैं, महाभूत गुण उपमानेन, जैसे महाभूत गुण होते हैं ना, उस उपमा से कारण गुणाः कार्यं संक्रामन्ति इति न्यायः। न्यायः कः, ये कारणगुणाः भवन्ति ते कारणगुणाः एव कार्ये आगच्छन्ति। नाम किं, महाभूतेन निर्मितः दिलीपः, महाभूतेषु ये ये गुणाः सन्ति ते सर्वेपि गुणाः दिलीपे आगच्छन्ति। अस्माकं वयमपि पञ्चमहाभूतेन निर्मिताः, किन्तु क्षमा नाम्नः गुणः अथवा परोपकाराय गुणाः सन्ति वा न वा इति चिन्तनीयं। दिलीपस्य तु आसन् इति कालिदासः लिखति। अस्तु, अग्रिमं श्लोकं प्रति गच्छामः। अग्रिमः सरल एव। अधुना अत्र दिलीपस्य वर्णनं समाप्तिं यास्यति। सवेलावप्रवलायां परीखीकृतसागराम् अनन्याशासनाम् उर्वीं शशासैकपुरीमिव। सः शशास हि गवन्। शशास, अत्र सर्वत्रापि भवद्भिः लिट् लकार एव दृश्यते। कस्मात्, कालिदासेन अपि स्वयं तत्र न दृष्टं खलु किं किम् अभूत्, तेन श्रुतमेव तावदेव। वाल्मीकादिभिः यद् रामायणम् इत्यादिकं रचितं तत् श्रुत्वा श्रुत्वा एव कालिदासः लिखति इति कृत्वा सर्वत्रापि कालिदासेन लिट् लकारः उपयुक्तः। परोक्षे लिट्, साक्षात् न दृष्टं, केवलं श्रुत्वा श्रुत्वा सः सर्वं संगृहीतवान् इति कृत्वा सः वदति, सः दिलीपः शशास नाम हि गवन्। What he गवन्? उर्वीं, उर्वीं पृथिवीं सः शशाक। अस्तु, he governed the earth. And how it was, that earth was, his kingdom was, उच्यते वेलावप्रवलयाम् इति अर्थं स्वीकुर्मः। That kind of earth, that kind of city which was having seashore as a boundary. हाँ, वेलावप्रवलयाम मतलब ऐसा राज्य जिस राज्य की बाउंड्री समुद्र थे, मतलब इस राज्य के चारों ओर समुद्र था। तो संपूर्ण अर्थ इसमें आ गया, संपूर्ण पृथ्वी का जो भी राज्य है, भारत देश जो है वो आ गया। भारत देश ही लेंगे या सब लेंगे पता नहीं, केवल भारत देश आएगा क्या? नहीं, क्योंकि भारत देश के ऊपर की ओर तो समुद्र नहीं है। चक्रवर्ती, Australia maybe. हाँ, Australia. सर्वम Yeah, it is India because Dilip Raja ruled over India. So it is that his kingdom went to मतलब from the lower Himalayas से लेके और till the boundary of the ocean. तो मतलब पूरा इंडिया आ जाता है उसमें। साइड में बांग्लादेश भी ले लो, पाकिस्तान भी ले लो, लेकिन it comes up to the bottom. The ocean is राजा जो होता था वो केवल भारत के चक्रवर्ती हम बोलेंगे, है कि नहीं? बाकी नहीं, ऐसा नहीं है, ऐसा नहीं है, क्योंकि वो एक राजा थे ना जिनके 7 बेटे थे, एंड ही डिवाइडेड द वर्ल्ड इनटू 7। तो उसमें ये है कि दे रूल्ड ओवर द 7 कॉन्टिनेंट्स। आई फॉरगेट द नेम ऑफ द किंग, पर there is a king who divided the world into 7 continents. I mean, divided his kingdom into 7. तो उनके ये सब है कि क्रौंच द्वीप इनका है, ये वाला द्वीप इनका है, वो सब लिखा है उसमें, पर मैं राजा का नाम भूल गई हूँ। पर इनका जो है कि having the shores of the sea, that is the complete southern part of India as his boundary. Next word is Parikhikrita Sagaram. Parikhikrita Sagaram means what? There used to be Parikha. Parikha in the sense, have you seen लाल किला? उसके बाजू में वो पानी का या एसिड या कुछ डालते थे शायद, वो उसको बोलते हैं परीखा। किले के बाहर कुछ सेफ्टी होने के लिए वो बड़े बड़े खंदके खनते थे। तो इस भारत देश के आजू बाजू में खंदके है और जो कि समुद्र है, उसके लिए That is a moat. मोट कहते हैं उसको।
मोट, हाँ यहाँ शब्द यहाँ मोट The दिया moat of the castle. Yeah. जी। ओके। अनन्या शासनाम उर्विम, सह उर्विम नाम पृथ्वीं, कीदृशीं पृथ्वीं, अनन्य अनन्य न अन्यः शासनं तत्र आसीत्, अन्यः राजा न कोऽपि आसीत् इति अर्थः। केवल अयम एव राजा, दिलीपः एव चक्रवर्ती राजा इति अर्थः। कीदृशं सः शशास, ही गवर्न, बट हाउ, एकपुरीम इव, एकपुरीम मीन्स a single city, like a single city he rule over India. That's how we can take. Okay, now let's see दिलीप मल्लिनाथ, सह नाम दिलीपः, वेला वप्रवलयाम, वेलाः समुद्रकूलानि, समुद्राणि समुद्राः क्षम्यतां, वेलाः नाम समुद्रकूलानि, वेलाकूले अपि वारिदेः इति विश्वः, विश्वकोशः अत्र कोट् क्रियते, वेला कूले वारिदेः कूले इति स्वीकर्तुं शक्यते। ताः एव वप्रवलयाः, वप्रवलयाः प्राकारवेष्टनानि, यस्याः ताम, सो पृथ्वीं विच इज हैविंग समुद्र एज प्राकारवेष्टन, प्राकारवेष्टन इसको अभी, प्राकारण का अर्थ होता है वेष्टन का अर्थ होता है कुछ कवर करना, इसको कैसे एक्सप्लेन करूं अभी। ताः एव वप्रवलयाः प्राकारवेष्टनानि यस्याः ताम, ये वाला फ्रेज मैं जरा और देखूंगा, मुझे इसके लिए कुछ समय चाहिए। स्यात् स्याच्चयो वप्रम अस्त्रियां, प्राकारः वर्णः शालः प्राचीनं प्रान्ततो वृत्तिः इति अमरः। अस्यापि अर्थः मया द्रष्टव्यः। परिखीकृतसागरां, परितः हो, परिखी इत्यस्य अर्थः दीयते, परितः खातं, खातं खनितं, परिखा दुर्गवेष्टनम, जो चारों ओर से, परितः मतलब सर्वतः, खातम मतलब जो खने गए हैं, परिखा इति उच्यन्ते, परिखा मतलब दुर्गवेष्टनम, खातम खेयम तु परिखाः इति अमरः। खन के लिए क्या बोलते हैं इंग्लिश में, डिग्ड, डिग ना, जो चारों ओर से खने गए हैं, that was digged by digged from all sides, right? That's how. अन्येषु अपि Dug from all sides. dug, ये dug हो जाएगा, okay. Dug from all sides, yeah. Okay. So just a minute, sorry. Vapravalayaha, what does that mean? वही वर्ड मेरे लिए और एक बार देखूंगा मैं। अच्छा, okay, thank you. एव वप्रवलयाः, देखूंगा मैं, ये शब्द मुझे क्लियर नहीं है इसलिए बता नहीं सकता मैं। अन्येषु अपि दृश्यते, वो सूत्र वगैरह कोट कर रहे हैं, वो सूत्र रहने दीजिएगा। अपरिखाः परिखाः संपद्यमानाः कृताः परिखीकृताः सागराः यस्याः ताम पृथ्वीं, मतलब मानो कि इस पृथ्वी के अथवा भारत के चारों ओर से वो खने गए हैं और उसमें पानी भरा है, ऐसे सागर, उस सागरों से, उन परिखों से